अभिवादये अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे तावत् प्रमुखाः वार्ताः। अद्य 67तमं गणतन्त्रदिवसम् आचरते निखिलमपि राष्ट्रम्। भारतस्य शौर्यं कर्तव्यमार्गे अद्य दृश्येत। राष्ट्रपतिः द्रौपदी मुर्मुवर्या पथसञ्चलनपरं सम्माननं गृह्णीयात्। इंडोनेशिया देशस्य राष्ट्रपतिः प्रबोवो सुबियांतो इत्यसौ अस्ति एतत्क्रमिकः गणतन्त्रदिवसावसरीयः मुख्यातिथिः। दूरदर्शने गणतन्त्रदिवसोत्सवस्य उच्चकोटिकदृश्य संयुतं साक्षात् प्रसारणं 50तः अधिकदृश्यांककैः जायेत। दूरदर्शनस्य अभ्यन्तरजालीय फलके वेब्स् इत्यत्र अपि द्रष्टुं शक्येत साक्षात् प्रसारणम्। राष्ट्रपतिः द्रौपदी मुर्मुवर्या गणतन्त्रदिवसस्य पूर्वसन्ध्यायाम् एकं राष्ट्रम् एकं निर्वाचनम् इत्यस्य माहात्म्यं प्रख्यापितवती। तया उक्तं प्रगतिमार्गे सहैव अग्रे गन्तव्यं भारतीयैः सर्वैः। राजधानीं नवदिल्लीं समेत्य दिल्ली सीमाः सर्वाः पिहिताः। कठोर सुरक्षा व्यवस्थायाः सर्वत्र प्रबन्धनं। राष्ट्रियाणि महत्त्वपूर्णानि भवनानि त्रिवर्णध्वजवर्णसंयुतानि आलक्ष्यन्ते। अथ च ऑस्ट्रेलियन ओपन इत्यस्य पुरुषैकलवर्गीये निर्णायके द्वन्द्वे अद्य जैनिक सिन्नर इत्येतस्य विरुद्धं क्रीडेत् ज्वेरेव इत्यसौ। द्वयोः मध्ये चतुर्थवारं प्रमुखा स्पर्धास्य आदेशः। सर्वादौ गणतन्त्रदिवसावसरीयाः शुभकामनाः सर्वेभ्यः। साम्प्रतं तावत् वार्ताः विस्तृतीकृताः। निखिलमपि राष्ट्रम् अद्य 67तमं गणतन्त्रदिवसमाचरति। भारतस्य शौर्यं सैन्यबलसहकृतं कर्तव्यमार्गे अद्य दृश्येत। राष्ट्रपतिः द्रौपदी मुर्मुवर्या पथसञ्चलनपरं सम्माननम् अद्य गृह्णीयात्। इंडोनेशिया देशस्य राष्ट्रपतिः प्रबोवो सुबियांतो एतत्क्रमिकस्य गणतन्त्रदिवसस्य मुख्यातिथिः अस्ति इत्यपि सर्वैः अवधातव्यम्। एतदतिरिक्तं दूरदर्शने गणतन्त्रदिवसोत्सवस्य उच्चकोटिकदृश्य संयुतं साक्षात् प्रसारणं 50तः अधिकदृश्यांककैः जायेत। दूरदर्शनस्य अभ्यन्तरजालफलके वेब्स् इत्यत्र अपि साक्षात् प्रसारणं भवन्तः द्रष्टुं शक्नुवन्ति। षट्सप्ततितमस्य गणतन्त्रदिवसस्य पूर्वसन्ध्यावसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः राष्ट्रं सम्बोधयन्ती न्यरूपयत् यत् गत 75 देशस्य नागरिकेभ्यः सामूहिकोल्लासस्य गौरवस्य च विषयः आसीत् इति। संविधानस्य कार्यान्वयनात् परम् एतानि 75 अस्माकं युवगणतन्त्रस्य सर्वतोमुखप्रगतेः साक्षिभूतानि इति। राष्ट्रपतिः अनेक विषयेषु सम्बोधनं स्वीयं विहितवती। तत्र विशेषतः द्रौपदी मुर्मुवर्या एकं राष्ट्रम् एकं निर्वाचनम् इत्यस्य विशेषलाभविषये अपि उक्तवती। देश में चुनाव को एक साथ संपन्न कराने के लिए संसद में पेश किया गया विधेयक एक और ऐसा प्रयास है जिसके द्वारा सुशासन को नए आयाम दिया जा सकते हैं। एक राष्ट्र एक चुनाव की व्यवस्था से शासन में निरंतरता को बढ़ावा मिल सकता है। नीति निर्धारण से जुड़े निष्क्रियता समाप्त की जा सकती है। संसाधनों की अन्यत्र खर्च हो जाने की संभावना कम हो सकती है तथा वित्तीय बोझ को कम किया जा सकता है। इनके अलावा जन हित में अनेक अन्य लाभ भी हो सकते हैं।
गणतन्त्रदिवसस्य अवसरे केन्द्रप्रशासनेन एतस्मिन् क्रमे अनेक गणमान्यजनेभ्यः पद्मपुरस्काराः घोषिताः सन्ति। एतस्यां सूच्यां 7 पद्मविभूषणानि, 29 पद्मभूषणानि अथ 13 पद्मश्रीपुरस्काराः सम्मिलिताः सन्ति। तावत् तत्र पुरस्कारप्राप्तेषु येऽपि जनाः तत्र सन्ति तेषु 23 महिलाः अपि तत्र सन्ति। तत्र विदेशस्थाः अपि जनाः 10 इति सन्ति। मरणात् परं 13 विजेतारः अपि तत्र पुरस्कारस्य सन्ति। भारतेण्डोनेशिया देशयोः मध्ये अनेकेषु महत्त्वपूर्णेषु विषयेषु सहमतिपत्राणि हस्ताक्षरितानि। नवदिल्ल्याः हैदराबाद हाउस इत्यत्र द्वयोः देशयोः मध्ये संवादानन्तरं विविधानि सहमतिपत्राणि हस्ताक्षरितानि। एतेषु सहमतिपत्रेषु स्वास्थ्य, पारंपरिक चिकित्सा, समुद्रक्षेत्र, सुरक्षा, सांस्कृतिक विनिमय, समाङ्किकीय विकासादि विषयाः प्राधान्यं भजन्ते। प्रधानमन्त्री नरेन्द्र मोदी इंडोनेशिया देशस्य राष्ट्रपतिः च संयुक्तवक्तव्ये द्विपक्षस्तरीयं सहयोगं शीर्षस्तरे नेतुं स्वप्रतिबद्धतां प्रकटितवन्तौ। भारतस्य प्रथमे गणतन्त्रदिवससमारोहे अपि इंडोनेशिया देशस्य राष्ट्रपतिः एव मुख्यातिथिः आसीत्। अथ एतस्मिन् क्रमे अपि इंडोनेशिया देशस्य राष्ट्रपतिः मुख्यातिथित्वं निभालयति इत्येतत् तथ्यं समक्षं पुरस्कुर्वता प्रधानमन्त्रिणा मोदिना विशेषप्रसन्नता प्रकटिता। इंडोनेशिया देशः वस्तुतः भारतस्य महत्त्वपूर्णमित्रम् इति निरूपयन् प्रधानमन्त्री भारतप्रशान्तेत्यादिषु विषयेषु द्वयोः देशयोः समेकितविचाराणामपि चर्चां विहितवान्। प्रधानमन्त्री मोदी भारतस्य इंडोनेशिया देशस्य च सहस्रवर्षप्राक्तनस्य सम्बन्धस्य विषये अपि विशेषतः चर्चितवान्। सांस्कृतिकक्षेत्रे अपि द्वाभ्यां देशाभ्यां सर्वविधसहयोगार्थं सततं कार्यं क्रियते इति प्रधानमन्त्री प्रत्यपादयत्। इंडोनेशिया राष्ट्रपतिः प्रबोवो सुबियांतो इत्यसौ अपि भारतेन सह दृढसहयोगविषयं समालक्ष्य स्वदेशगताम् अपि प्रतिबद्धतां प्रकटितवान्। तेन प्रधानमन्त्री मोदी इंडोनेशिया देशयात्रायै अपि निमन्त्रितः। एतेन सहैव इंडोनेशिया देशस्य राष्ट्रपतिः विविधक्षेत्रेषु सहयोगप्रदानार्थं भारतं प्रति कृतज्ञतां प्रकटितवान्। प्रशासनेन देशगत गौरव वैभव प्रवर्धकस्य गणतन्त्रदिवसावसरीय पथसञ्चलनस्य सुरक्षा व्यवस्था सर्वतः सुदृढा कृता अस्ति। एतस्मिन् विषये विज्ञापितम् अस्ति यत् अद्य प्रातः 10:30 गणतन्त्रदिवसावसरीयं पथसञ्चलनम् आरब्धं स्यात्। ततः च एतस्य समापनं द्विप्रहरे प्रायः 12:30 यावत् जायेत। दिल्लीगता यातायातव्यवस्था तावत् यातायातारक्षिभिः अद्य प्रातः 4:00 सुचारुतया सम्पाद्यमाना। तेन सह दिल्ल्याः सीमक्षेत्रेषु ह्यः रात्रेः 9:00 आरभ्य एव अनेके प्रतिबन्धाः प्रवर्तिताः सन्ति। गणतन्त्रदिवसस्य अवसरम् अभिलक्ष्य आरक्षि, अग्निशामक, गृहरक्षक, नागरिकरक्षा परिष्कारसेवा इत्येतेषां 240,900 कर्मिणः वीरतापदकैः पुरस्कृताः सन्ति। यत्र 95 भटेभ्यः वीरतापदकानि, 1,100 संख्याकेभ्यः विशिष्टसेवानुगुणं राष्ट्रपतिपदकानि, 46,700 संख्याकेभ्यः च प्रशंसनीयसेवापदकानि प्रदत्तं गतानि। 95 संख्याकेषु प्राप्तवीरतापुरस्कारेषु आधिक्येन माओवादप्रभावितक्षेत्रेषु नियोजिताः भटाः सन्ति। विशिष्टसेवार्थं प्राप्तराष्ट्रपतिपदकेषु 1,100 संख्याकेषु 85 संख्याकाः आरक्षिसेवासम्बद्धाः सन्ति। अथ प्रशंसनीयसेवार्थं सम्मानितेषु 46,700 संख्याकेषु अपि 34,600 संख्याकाः आरक्षिसेवासम्बद्धाः एव सन्ति इति अवधेयं तथ्यम्। उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः ह्यः महाकुम्भस्थलं प्रयागराजं पुनरपि प्राप्तवान्। असौ मौन्यमावस्यायां समनुष्ठास्यमानस्य अमृतस्नानस्य सज्जतायाः समीक्षां कर्तुं तत्र गतः आसीत्। तत्र असौ साधुभिः सज्जनैः च सह पूजार्चनादिकं सम्पाद्य कल्याणसेवाश्रमे शृङ्गेरी शङ्कराचार्यं भारतीतीर्थमहाराजमपि सम्मिलितवान्।
महाकुम्भस्थले प्रयागराजे अपि गणतन्त्रदिवसपरं दृश्यादिकं स्पष्टतः लभ्यमानमस्ति। तत्र आगच्छद्भ्यः भक्तेभ्यः विशेषप्रकारिका संविधानवीथिका निर्मिता अस्ति। एषा च तत्र विशेषाकर्षणस्य केन्द्रत्वं भजमाना। संविधानस्य विशेषतादिकं समेत्य संविधाननिर्मातृजनानां महत्त्वपूर्णभाषणान् साह तावदेतस्यां वीथिकायां दरीदृश्यन्ते। सर्वं पाठं श्रावं च अत्र आगच्छन्तः जनाः भारतस्य संविधानसम्बद्धाः महत्त्वपूर्णाः सूचनाः प्राप्तुं सर्वथा शक्ताः। हमास इत्येतेन आतङ्किसङ्घटनेन बन्धकरूपेण गृहीताः 4 इस्रायेलसैनिकाः मोचिताः। सर्वाः एताः हमास सङ्घटनेन रेड् क्रास् इत्येतस्य सङ्घटनस्य अन्ताराष्ट्रियसमितेः हस्ते समर्पिताः। हमास सङ्घटनेन युद्धविरामसहमतिक्रमे एषः निर्णयः कृतः यत्र पक्षद्वयेन बन्धकरूपेण गृहीतानां जनानां मोचनार्थं परस्परं सहमतिः अभवत्। वस्तुतः मुक्ताः सर्वाः सैनिक्यः 23-2000 वर्षस्य अक्टोबर् मासस्य 7 दिनाङ्कात् आरभ्य हमास सङ्घटनेन निगडिताः आसन्। जर्मनी देशीयः अलेक्जेण्डर् ज्वेरेव् इत्यसौ ऑस्ट्रेलियन् ओपन् इति टेनिस् स्पर्धामालिकायाः निर्णायकचक्रं प्राविशत्। अवधेयमस्ति यत् असौ सर्बिया देशीयं सुप्रसिद्ध टेनिस् क्रीडकं नोवाक् जोकोविच् इत्येतं स्पर्धायाः प्रारम्भिके एव भागे सारल्येन पराजयत। ततोऽनन्तरं ज्वेरेव् इत्यसौ अस्याः स्पर्धामालिकायाः निर्णायकचक्रे स्वीयं स्थानं सुनिश्चितीकृतवान्। अद्य तावत् इटलीदेशस्य टेनिस् क्रीडकस्य जे सिन्नर् इत्येतस्य विरुद्धं निर्णायिका स्पर्धा जायेत। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।